भक्तजनों, अगर आप धन की समस्या से ग्रसित हैं, गरीबी पीछा नहीं छोड़ रही है, आप शत्रु से परेशान हैं, शत्रु आपको कदम कदम पर नुकसान पहुंचाने की सोचते हैं, तो श्री माता महालक्ष्मी जी का यह मंत्र 108 बार नित्य जाप करना शुरू कर दीजिए। भक्तजनों, अगर आप किसी कारण से मंत्र का जाप नहीं कर सकते हैं तो 108 बार सच्ची श्रद्धा से इस मंत्र को अवश्य सुने। माता रानी की कृपा आप पे अवश्य बरसेगी। भक्तजनों, आइए श्रद्धापूर्वक माता के इस मंत्र का श्रवण करते हैं। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी, हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे। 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 महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी, हरिप्रिये। नमस्तुभ्यं नमस्तुभ्यं दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी। हरिप्रिये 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 नमस्तुभ्यं नमस्तुभ्यं दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी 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 हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी। हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी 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 हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दया। दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं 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 दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी। हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी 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 हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे।